अथ श्रीशिव अष्टोत्तरशतनामस्तोत्रम्। शिवो महेश्वरः शम्भुः पिनाकी शशिशेखरः वामदेवो विरूपाक्षः कपर्दी नीललोहितः शङ्करः शूलपाणिश्च खट्वाङ्गी विष्णुवल्लभः शिपिविष्टोऽम्बिकानाथः श्रीकण्ठो भक्तवत्सलः भवः शर्वस्त्रिलोकेशः शितिकण्ठः शिवाप्रियः उग्रः कपालिकामारिः अन्धकासुरसूदनः गङ्गाधरो ललाटाक्षः कालकालः कृपानिधिः भीमः परशुहस्तश्च मृगपाणेर्जटाधरः कैलासवासी कवची कठोरस्त्रिपुरान्तकः वृषाङ्को वृषभारूढो भस्मोद्धूलितविग्रहः सामप्रियस्वरमयस्त्रयीमूर्तिर्रणीश्वरः सर्वज्ञः परमात्मा च सोमसूर्याग्निलोचनः हविर्यज्ञमह्यः सोमः पञ्चवक्त्रः सदाशिवः विश्वेश्वरो वीरभद्रो गणनाथः प्रजापतिः हिरण्यरेता दुर्धर्षो गिरीशो नगः भुजङ्गभूषणो भर्गो गिरिधन्वी गिरिप्रियः कृत्तिवासाः पुरारातिर्भगवान् प्रमथाधिपः मृत्युञ्जयः सूक्ष्मतनुर्जगद्व्यापी जगद्गुरुः व्योमकेशो महासेन जनकश्चारुविक्रमः रुद्रो भूतपतिस्थाणुरहिर्बुद्ध्यो दिगम्बरः अष्टमूर्तिरनेकात्मा सात्विकः शुद्धविग्रहः शाश्वतः खण्डपरशुरजः पाशविमोचकः मृडः पशुपतिर्देवो महादेवो व्ययो हरिः पोषदन्तभिदव्यग्रो दक्षाध्वरहरो हरः भगनेत्रभिधव्यक्तः सहस्रपात् अपवर्गप्रदोऽनन्तस्तारकः परमेश्वरः एवं श्रीशम्भुदेवस्य नाम्नामष्टोत्तरं शतम् इति श्रीशिव अष्टोत्तरशतनामस्तोत्रं सम्पूर्णम्।